अहम डॉक्टर प्रताप कुमार मेहर कक्षायाम् अस्यां सर्वेषां कृते पुनरेकवारं स्वागतं चिकीर्षामि। UGC नेट 2025 तत्र यूनिट VI अस्ति एवं तत्र आदौ तु पारिभाषिकशब्दाः इति लिखितमस्ति, नाम संज्ञाप्रकरणं यत् अस्माभिः पठितं। तत्परं तत्र सन्धिः वर्तते। अद्यतनविषयः सन्धिः। वयं सन्धिं स्वीकृत्य वयम् अद्य चर्चां कुर्मः तथा चर्चा विधास्यते। अत्र द्रष्टुं शक्यते, अहं तु बारम्बारं दर्शयामि, नाम यूनिट VI तत्र पारिभाषिकशब्दाः, सन्धि, सुबन्तः, समास, तद्धित एवं रूपेण त्रयोदश तत्र उपविभागाः सन्ति। आदौ पारिभाषिकशब्दाः तथा संज्ञाप्रकरणं जातम्, इदानीं सन्धिः वर्तते। तर्हि सन्धिः तत्र तु अस्माकं नेट सिलेबस मध्ये सन्धेः तावत् भेदत्रयं दत्तमस्ति: असन्धिः, हल् सन्धिः, विसर्ग सन्धिश्च। तर्हि आदौ वयम् असन्धिं स्वीकृत्य पठामः। सन्धिः। तर्हि असन्धिः पठनात् पूर्वं सन्धि नाम किम्? अस्माभिः पूर्वं पठितं संहिता। कदाचित् छात्राः कथयन्ति सन्धेः नामान्तरमेव संहिता भिन्ना, सन्धिः भिन्नः। तत्र तु मया उक्तं द फर्स्ट स्टेज इज संहिता एंड द लास्ट स्टेज इज सन्धि। कदाचित् सन्धि न भवति चेदपि तत्र संहिता जायते। कथमिति अग्रे पश्यामः। अत्र PPT मध्ये दत्तमस्ति, अहम् एकैकं कृत्वा दर्शयामि। तर्हि तस्मात् प्राक् सन्धेः तावत् प्रकृतिप्रत्ययः कः? मनसि प्रश्नः जायते, सन्धेः प्रकृतिप्रत्ययः कः? अत्र लिखितमस्ति, द्रष्टुं शक्यते अस्माभिः चित्रपटले। अत्र PPT मध्ये सम प्लस डोधाय नाम धा धातोः प्लस की नाम इ प्रत्ययस्य कृते तत्र सन्धि शब्दः निष्पन्नः। सम धा इ की इत्यस्य इ रूपेण परिवर्तनम्। तर्हि सन्धि शब्दस्य एवं निष्पन्न इति सामान्य रूपेण कथितमस्ति। तत्परम् अहं तु कथयामि, कदाचित् सन्धि न भवति चेदपि संहिता जायते। तर्हि संहितायाः किं लक्षणम्? सूत्रं किम्? तत्र तु संज्ञाप्रकरणे अस्माभिः पठितं परः सन्निकर्षः संहिता। यतो हि सन्धि विषये अपि समागच्छति, एतदर्थं पुनः एकवारम् अहं कथयामि। परः सन्निकर्षः संहिता। पर नाम अतिशयः, सन्निकर्षः सामीप्यं, समीपता इति सामीप्यं संहिता। तत्र पाणिनीय सूत्रानुसारं तर्हि परः सन्निकर्षः संहिता नाम अतिशय सन्निकर्ष, परन्तु सूत्रे दत्तं नास्ति केषां सन्निकर्षः? वर्णानां। कयोः सन्निकर्षः? वर्णयोः सन्निकर्षः। द क्लोजनेस ऑफ लेटर्स, देन इट इज कॉल्ड संहिता। तर्हि कदाचित् शब्दे अपि क्लोजनेस भवति खलु? वयम् अत्र द्रष्टुं शक्नुमः, अस्माभिः द्रष्टुं शक्यते यत् बारम्बारम् अहं कथयामि, पुस्तकम् अत्र दीयते, पुस्तकम्। एवं रूपेण यदि पुस्तकं शब्दं स्वीकुर्मः तर्हि पुस्तकम् इत्यस्मिन् शब्दे प अनन्तरम् उ अस्ति, पुनः स अनन्तरं त अस्ति। एवं रूपेण तत्र अनेके वर्णाः सन्ति, एवं च तेषां वर्णानाम् अत्र संयोजनम् अस्ति, क्लोजनेस अस्ति, सामीप्यम् अस्ति, सन्निधिः वर्तते, सन्निकर्षः अस्ति। सिनोनिम्स, ऑल आर सिनोनिम्स, सन्निकर्षः, सन्निधि, सामीप्यम् इति। तर्हि पुस्तकम् इत्यस्मिन् शब्दे प उ स त क अ म एते वर्णाः सन्ति। अत्र तु संहिता
परः सन्निकर्ष संहिता सूत्रानुसारं केवलं संहिता अस्ति न तु सन्धिः। एतावत् पर्यन्तम् अत्र सन्धिः न वर्तते, संहिता अस्ति। तर्हि सन्धि न भवति चेत् अपि संहिता भवति। पुनः संशयः वर्तते, सन्देहः वर्तते, प्रश्नः जायते। नाम कः सन्धिः? पुल्लिङ्गे अस्ति सन्धि सन्धि सन्धयः कवि कवि कवयः। वर्णानां परस्परं विकृतिमत् सन्धानं सन्धिः। एवं रूपेण तत्र डेफिनेशन क्रियते। वर्णानां परस्परं विकृतिमत् सन्धानं सन्धिः। वर्णानां परस्परं विकृतिमत् सन्धानं, सन्धानं नाम अनुसन्धानं। तर्हि विकृतिमत् किम्? अत्र अस्य शब्दस्य कः अर्थः? विकृतिमत् विकारः, व्यत्ययः, व्यतिक्रमः, सिनोनिम्स। ताहले कोण? किम विकृतिमत्? वर्णानां परिवर्तनं, परिवर्तनं तत्र विकृतिमत्, विकारः परिवर्तनं। यदा वर्णानां परिवर्तनं भवति तदा सन्धिः भवति। एवं रूपेण डेफिनेशन क्रियते। वर्णानां परस्परं विकृतिमत् सन्धानं सन्धिः। तर्हि अत्र लिखितमस्ति सन्धिकार्ये वर्णस्य वर्णयोः मध्ये यत् परिवर्तनम्, अत्र यत् परिवर्तनं दृश्यते तत्र तु सन्धिः, परन्तु परिवर्तनं कथं भवति, केन उपायेन भवति? चतुर्धा संभावयितुं शक्यते। कथं? कदाचित् आदेशत्वेन भवति। वर्णानां मध्ये यत् परिवर्तनं कदाचित् आदेशत्वेन भवति, कदाचित् आगमत्वेन भवति, कदाचित् लोपत्वेन भवति, कदाचित् प्रकृतिभावत्वेन भवति। तर्हि आदेशः कः, आगमः कः, लोपः कः, प्रकृतिभावः कः, एतत् सर्वं तु आदौ ज्ञातव्यं भवति। सन्धिकरणात् प्राक् एतस्य ज्ञानं नितराम् आवश्यकम्। आदेशः, आगमः, लोपः, प्रकृतिभावः। नाम वर्णयोः मध्ये यदा परिवर्तनं क्रियते, आदेशरूपेण अत्र परिवर्तनं जातम्, आगमभावेन अत्र परिवर्तनं जातम्, अत्र लोपः दृश्यते, नाम लोपः अस्ति, अत्र प्रकृतिभावः अस्ति, एतदर्थं सन्धिकार्यं न विद्यते। एवं यदा उच्यते तर्हि तस्मिन् विषये तु ज्ञातव्यं, तत्परमेव सन्धिः। तर्हि वयम् इदानीं पुनः जानीमः आदेशः कः इति। प्रथमे आदेशत्वेन यत् परिवर्तनं, तर्हि आदेशः कः? कः आदेशः? शत्रुवत् आदेशः। शत्रुवत् आदेशः। शत्रुवत् आदेशः कथं? शत्रुवत् नाम किम्? नाम कदाचित् शत्रु भवति चेत् तस्मिन् स्थाने तस्य व्यक्तेः यः शत्रु स नायति, नागच्छति। तर्हि शत्रु तिष्ठति चेत् कदाचित् शत्रु नागच्छति, नाम शत्रुः यः शत्रु भवति, भिन्न व्यक्ति, स नागच्छति। यद्यपि तिष्ठति पूर्वस्मात् कालात्, यदि शत्रु आगच्छति सः तस्मात् स्थानात् निवृत्तः भवति, उत्थाय गच्छति अन्यत्र कुत्रापि। एवं रूपेण शत्रुवत् आदेशः नाम यदि पूर्वस्थितं वर्णं निरस्य नूतन वर्णस्य उदयः तदा एव आदेशः। अत्र लिखितं, मया लिखितमस्ति पूर्वस्थितं वर्णं निरस्य। तत्र शब्दे पूर्वे यः वर्णः भवति, नूतन वर्णः यदा आयाति पूर्ववर्णस्य तत्र कर्तनं भवति, नाम कुत्रचित् गच्छति, एवं च नूतनवर्णस्य तत्र आदेशः जायते। अयं यः आदेशः क्वचित् पूर्वस्य स्थाने, क्वचित् परस्य स्थाने, क्वचित् पूर्वपरयोः स्थाने। परन्तु अत्र तु एकः नियमः अस्ति, कृपया मनसि स्थापयन्तु। पूर्वपरयोः स्थाने प्रवर्तमान आदेशः न आदेशः, एकादेशः नाम्ना व्यवह्रियते, एकादेशः इति उच्यते। यदि उभयोः वर्णयोः तत्र रिप्लेस भवति तर्हि परिवर्तनं भवति, नाम उभयोः वर्णयोः तत्र कर्तनं भवति, तदा एक आदेशः नाम एकादेशः भवति, न तु केवलम् आदेशः।
केवलं परस्य वर्णस्य नो चेत् पूर्वस्य वर्णस्य एकस्य यदि कर्तनं भवति तर्हि आदेशः उभयोर्भवति एकादेशः सः एव भेदः द्वयोर्मध्ये आदेश एवं च एकादेशः मध्ये ज्ञातव्यम् इति अत्र उदाहरणम् अस्माभिः द्रष्टुं शक्यते इति प्लस् अत्र इत्यत्र कः सन्धि अस्ति अग्रिमे काले जानीमः परन्तु अत्र आदेशः अस्ति वा न वा इति इदानीम् अस्माभिः परिशीलनं क्रियते।